स्वयं भुवा भूतहितेन भूतले समञ्जसज्ञान विभूतिचक्षुषा विराजितन्येन विधुन्वता तमः क्षपाकरेणेव गुणोत्करहि करहि प्रजापतिर्यः प्रथमं जिजीविषुः सशासकृष्यादि सुकर्मसु प्रजाः प्रबुद्धतत्त्वः पुनरद्भुतोदयो मम त्वतो निर्विविदे विदंवरः विहाय यः सागरवारिवाससं वधूमिवेमं वसुधा वधूं सतीं मुमुक्षुरिक्ष्वाकुकुलादिरात्मवान् प्रभु प्रबभ्राज सहिष्णुरच्युतः स्वदोषमूलं स्वसमाधितेजसा निनायो निर्दय भस्मसात्क्रियां जगादतत्त्वं जगतीर्थिनिञ्जसा बभूव च ब्रह्मपदामृतेश्वर सविस्वचक्षुर्विषुवोर्चितः सतां समग्र विद्यात्मवपुर्निरञ्जनः पुनातु चेतो मम नाभिनन्दनो जिनोज्जितक्षुल्लकवादिशासनः अष्टापतमुक्तिप्राप्ताय श्री वृषभनाजिनेन्द्राय नमो नमः। यस्य प्रभावात्रिवच्युतस्य क्रीडास्वपेक्षीव मुखारविन्दः अजेयशक्तिर्भुवि बन्धुवर्गश्चकार नामाजितेत्यवन्द्यम् अद्यापि यस्याजितशासनस्य सतां प्रणेतुः प्रतिमङ्गलार्थं प्रगृह्यते नाम परं पवित्रं स्वसिद्धिकामेन जनेन लोके यः प्रादुराशीत् प्रभुशक्तिभूम्ना भव्याशयालीन कलङ्कशान्त्यै महामुनिर्मुक्तघनोपदेहो यथारविन्दाभ्युदयाय भास्वान् येन प्रणीतं पृथुधर्मतीर्थं ज्येष्ठं जनः प्राप्य जयन्ति दुःखं काङ्गमृदं चन्दनपङ्कशीतं गजप्रवेकायव घर्मतप्ताः सब्रह्मनिष्ठः सममित्रशत्रुर्विद्या विनिर्वान्तकषाय दोषः लब्धात्मलक्ष्मीरजितो जितात्मा जिनश्रियं मे भगवान् विदत्ताम् इति श्री सिद्धर्कुटमुक्तिप्राप्ताय श्री अजितनाथजिनेन्द्राय नमो नमः। त्वंशम्भवः सम्भवतर्षरोगैः सन्तप्यमानस्य जनस्य लोके आसीरिहाकस्मिको विद्यो यथा नाथ रुजां प्रशान्तै अनित्यमत्राणमहं क्रियाभिः प्रसक्तमिथ्याद्यवसाय दोषम् इदं जगज्जन्म जरान्तकार्तं निरञ्जनान् शान्तिमजीगमस्त्वं शत्रुदोन्मेषचलं हि सौख्यं तृष्णामयाप्यायनमात्रहेतुः तृष्णाविवृद्धिश्चितपत्यजस्रन्तापस्तदायासैतीत्यवादीः बन्धश्च मोक्षश्च तयोश्च हेतु बद्धश्च मुक्तश्च फलं च मुक्ते स्याद्वादिनो नाथ तवैव युक्तन्नैकान्तद्रष्टे स्तमतोषि शास्ता शक्रोप्यशक्तस्तव पुण्यकीर्ते स्तुत्यां प्रवृत्तः किमुमाद्रशोग्यः तथापि भक्त्या स्तुतपादपद्मो ममाहृदेयाः शिवतातिमुच्चै इति श्री धवलकुटमुक्तिप्राप्ताय श्री शम्भवनाजिनेन्द्राय नमो नमः। गुणाभिनन्दादभिनन्दनो भवान् दया बधून् शान्ति सखीमसिश्रियत् समाधितन्तस्तदुपोपत्तये द्वेन निर्ग्यन्थे गुणेन चायुजत् अचेतने तत्कृतबन्धजेऽपि च ममेदमित्याभिनिवेशिकग्रहात् प्रभङ्गुरे स्थावरनिश्चयेन चक्षतं जगत्तत्त्वमजिग्रहद् भवान् क्षुदादिदुःखः प्रतिकारतस्थितिर्नचेन्द्रियार्थप्रभवाल्पसौख्यत ततो गुणो नास्ति च देहदेहिनोरितीदमित्थं भगवान् व्यजिज्ञपत् जनोति लोलोप्यनुबन्धदोषितो भयादकार्येषु हि न प्रवर्तते इहाप्यमुत्राप्यनुबन्धदोषवित् कथं सुखे संसजतीति च ब्रवीत् स चानुबन्धोऽस्य जनस्य तापकृत्रशो विवृद्धिः सुगतो न च स्थितिः इति प्रभो लोकहितं यतो मतं ततो भवानेव गतिः सतां मतः इति श्री अनन्तकुटमुक्तिप्राप्ताय श्री अभिनन्दनाजिनेन्द्राय नमो नमः। अनुवर्थ संजय सुमतिर्मुनिस्त्वं स्वयं मतं मेन सुयुक्तिनीतं यतश्च शेषेषु मतेषु नास्ति सर्वक्रियाकारकतत्त्वसिद्धिः अनेकमेकञ्च तदेव तत्त्वं भेदान्वयज्ञानमिदं हि सत्यं मृषोपचारोऽन्यतरस्य लोपे तच्छेषे लोपोऽपि ततोऽनुपाख्यं सतः कथञ्चित् तदसत्त्वशक्तिः खेनास्ति पुष्पन्तरुषु प्रसिद्धं सर्वस्वभावाच्युतमप्रमाणं स्वभाग्विरुद्धं तव दृष्टितोऽन्यत् न सर्वथा नित्यमुदित्यपेति न च क्रियाकारकमत्र युक्तं नैवासतो जन्मसतो न नाशो दीपस्तमः पुद्गलभावतोऽस्ति विधिर्निषेधश्च कथञ्चिदिष्टौ विवक्षया मुख्यगुणव्यवस्था इति प्रणीतिः सुमतेस्तवेयं मतिप्रवेकः स्तुतोऽस्तु नाथ इति श्री अविचलकुटमुक्तिप्राप्ताय श्री सुमतिनाथजिनेन्द्राय नमो नमः। पद्मप्रभः पद्मपलाशुलिष्यः पद्मालयालिङ्गितचारुमूर्तिः बभौ भवान् भव्यपयोरुहाणां पद्माकराणामेव पद्मबन्धुः बभार पद्मां च सरस्वतीं च भवान् पुरस्तात् प्रतिमुक्तिलक्ष्म्याः सरस्वतीमेव समग्रशोभान् सर्वज्ञलक्ष्मीं ज्वलितां विमुक्तः शरीररश्मिप्रसरः प्रभोस्ते बालार्करश्मिच्छ विरारिलेप नरामराकीर्णसभां प्रभावच्छैलस्य पद्माभमणिः सुसानुं नभस्थलं पल्लवयन्निवत्वं सहस्रपत्राम्बुजगर्वचारै पादाम्बुजै पातितमारदर्पो भूमौ प्रजानां विजहर्तभूत्यै गुणाम्बुधिर्विप्रुसमप्यजस्रन्नाखण्डलस्तोतु मलन्तवर्षे प्रागेव माद्रक् किमुताति भक्तिर्मां बालमालापयतीदमित्थम् इति श्री मोहनकुटमुक्तिप्राप्ताय श्री पद्मप्रभजिनेन्द्राय नमो नमः। स्वास्थ्यं यदात्यन्तिकमेष पुंसां स्वार्थो न भोगः परिभङ्गुरात्मा त्रशोऽनुषङ्गा न च तापशान्तिरितीदमाख्यात् भगवान् सुपार्श्वः अजङ्गमञ्जङ्गमनेयन्त्रं यथा तथा जीवधृतं शरीरं बीभत्सुपूतिक्षयितापकञ्च स्नेहो वृथा तेति हितं त्वमाख्यः अलङ्घ्यशक्तिर्भवितव्यते यं हेतुद्वयाविष्कृतकारलिङ्गा अनीश्वरो जन्तुरहं क्रियार्थः संहत्यकार्येष्वित साध्ववादी बिभेति मृत्योर्न ततोऽस्ति मोक्षो नित्यं शिवं वाञ्छति नास्य लाभः तथापि बालो भयकामवश्यो वृथा स्वयं तप्यत इत्यवादीः सर्वस्य तत्त्वस्य भवान् प्रमाता मातेव बालस्य हितानुशास्ता गुणावलोकस्य जनस्य नेता मयापि भक्त्या परिणूय सिद्ध्यः इति श्री प्रवासकुटमुक्तिप्राप्ताय श्री सुपार्श्वनाथजिनेन्द्राय नमो नमः। चन्द्रप्रभं चन्द्रमरीचिगौरं चन्द्रं द्वितीयं जगतीव कान्तं वन्दे विवन्द्यं महतां रशीन्द्रं जिनं जितस्वान्तकषाय बन्धं यस्याङ्गलक्ष्मी परिवेश भिन्नं तमस्तमोरेरिव रश्मि भिन्नं ननासभायं बहुमान सञ्चध्यान प्रदीपातिशयेन भिन्नं स्वपक्षस्थित्य मदावलिप्ता वाक्सिंगनादैर्विमदा बभूवुः प्रवादिनो यस्य मदादगण्डा गजा यथा केसरिणो निनादैः यः सर्वलोके परमेष्टितायाः पदं बभूवाद्भुतकर्म तेजाः अनन्तधामाक्षरविश्वचक्षुः समन्तदुःखक्षयशासनश्च सचन्द्रमा भव्यकुमुद्वतीनां विपन्नदोषाभ्रकलङ्कलेपः व्याकोशवाङ्न्यायमयूखमालः पूयात् पवित्रो भगवान् मनो मे इति श्री ललितकुटमुक्तिप्राप्ताय श्री चन्द्रप्रभजिनेन्द्राय नमो नमः। एकान्तदृष्टिप्रतिषेधितत्वं प्रमाणसिद्धं तदतत्स्वभावं त्वया प्रणीतं सुविदे स्वधाम्ना नैतत्समालीढ पदं त्वदन्यै तदेव च स्यान् तदेव च स्यात् तथा प्रतीतेस्तव तत्कथञ्चित् नात्यन्तमन्यत्वमनन्यता च विधिर्निषेधश्च च शून्यदोषात् नित्यं तदेवेदमिति प्रतीतेर्न नित्यमन्यत् प्रतिपत्तिसिद्धेन
तद्विरुद्धं बहिरन्तरंग निमित्त नैमित्तिक योग तस्ते अनेकमेकंच पदस्य वाच्यं रक्षा इति प्रत्ययवत् प्रकृत्या आकांक्षिणः स्यादिति वै निपातो गुणानपेक्षे नियमेपवादः गुणप्रदानार्थमिदं हि वाक्यं जिनस्य ते तद्दुषितामपथ्यं ततो विवन्द्यं जगदीश्वराणां ममापि साधोस्तव पादपद्मम् इति श्री सुप्रकृतमुक्तिप्राप्ताय श्री सुविधिनाथ जिनेन्द्राय नमो नमः। न शीतलाश्चन्दन चन्द्ररश्मयो न गाङ्गमम्भो न चहारयष्टयः यथा मुनिस्ते नघवाक्यरश्मयः शमाम्बुगर्वाः शिशिरा विपश्चितां सुखाभिलाषा नलदाः मूर्छितं मनो निजञ्जानमयामृताम्बुभिः व्यदिद्यपस्त्वं विशदाः मोहितं यथाभिषगमन्त्रगुणैः स्वविग्रहं स्वजीवते कामसुखे च तृष्णया दिवाश्रमार्ता निशिशेरते प्रजाः त्वमारनक्तं दिवमप्रमत्वा न जागरे वात्मविशुद्धवर्त्मनि अपत्यवित्तोत्तरलोकतृष्णया तपस्विनः केचन कर्म कुर्वते भवान् पुनर्जन्म जराजिहासया त्रयीं प्रवृत्तिं समधीरवारुणत् त्वमुत्तमज्योतिरजः क्व निर्वृतः क्वते परे बुद्धिलबुद्धवक्षिताः ततः सुनिःश्रेयस भावना परैर्बुधप्रवेकैर्जिन शीतलेड्यशे विद्युतर्कूर्तमुक्तिप्राप्ताय श्री शीतलनाथ जिनेन्द्राय नमो नमः। श्रेयांजिनः श्रेयसि वर्त्मनि माह श्रेयः प्रजाः सा सदजेयवाक्यः भवांश्चकासे भुवनत्रयेऽस्मिन्नेको यथा वीतघनो विवस्वान् भिर्विषक्तप्रतिषेधरूपः प्रमाणमत्रान्यतरत्प्रधानं गुणोपरो मुखनियाम हेतुर्नयः सदृष्टान्तसमर्थनस्ते विवक्षितो मुख्येति स्तुतिन्यो गुणो विवक्षो न निरात्मकस्ते तथा मित्रानुभयादिशक्तिर्द्वयावधिः कार्यकरं हि वस्तु दृष्टान्तसिद्धा उभयोर्विवादे साध्यं प्रसिद्धेन तु तादृगस्ति यत्सर्वथैकान्तनियामि दृष्टं त्वदीयदृष्टिर्विवत्यशेषे एकान्तदृष्टिप्रतिषेधसिद्धिर्न्याये सुभिर्मोहरुपुण्यरस्य अस्य स्म कैवल्यविभूतिसम्राट् ततः स्वमर्हन्नसिमिस्तवार्यः इति श्री संकुलकृतमुक्तिप्राप्ताय श्रीनाथ जिनेन्द्राय नमो नमः। शिवासु पूज्योभिधेयक्रियासु तम्बासु पूज्यस्त्रिदशेन्द्र पूज्यः मयापि पूज्योल्पुधिया मुनीन्द्र दीपार्चशाकिं तपनो न पूज्यः न पूज्यार्थस्त्वैवीतरागे न निन्दया नाथो विवान्तवैरे तथापि ते पुण्यगुणस्मृतिर्नः पुनातु चित्तं दुरिताञ्जनेभ्यः पूज्यं जनन्त्वार्चयतो जनस्य सावद्यलेशो बहुपुण्यराशौ दोषाय नालङ्कणिका विशस्य न दूषिका शीत शिवाम्बुरासौ यद्वस्तु वायं गुणदोषसूतेर्निमित्तमभ्यन्तरमूलहेतो अध्यात्मवृत्तस्य तदङ्गभूतमभ्यन्तरं केवलमप्यलन्ते अयेतरोपादि समग्रतेयं कार्येषु ते द्रव्यगतः स्वभावः नैवान्यथा मोक्षविदिश्च पुंसां तेना विवन्द्यस्त्वं ऋषिर्बुधानां श्री चंपापुरस्य मन्दारगिरितामुक्तिप्राप्ताय श्री वासुपूज्य नमो नमः। ययेव नित्यक्षणिकादयो नया मिथोनपेक्षाः स्वपरप्रणासिनः तयेव तत्त्वं विमलस्य ते मुनेः परस्परेक्षाः स्वपरोपकारिणः यथैकशः कारकमर्थसिद्धये समीक्षशेषं स्वसहायकारकं तथैव सामान्यविशेषमात्रिका नयास्तवेष्टा गुणमुख्यकल्पतः परस्परीक्षान्वयभेदलिङ्गतः प्रसिद्धसामान्यविशेषयोस्तव समग्रतास्ते स्वपरावभासकं यथा प्रमाणं भुवि बुद्धिलक्षणं विशेष्यवाचस्य विशेषणं वचो यतो विशेष्यं विनियम्यते च यत् तयोश्च सामान्यमते प्रसज्यते विवक्षितात् स्यादिति तेन्यवर्जनं नयास्तव स्यात् पदसत्यलाञ्छिता रसोपविद्धा इव लोहधातवः भवन्तभिप्रेतगुणा यतस्ततो भवन्तमार्याः प्रणता हितैषिणः इति श्री सुवीरकृतमुक्तिप्राप्ताय श्री विमलनाथ जिनेन्द्राय नमो नमः। अनन्तदोषाशय विग्रहो ग्रहो विषङ्गवान्मोहमयश्चिरङ्ग्रदि यतोजितस्तत्त्वरचौ प्रसीदता त्वया ततो भूर्भगवानन्तजित् कषाय नाम्नां दुस्तां प्रमाथिनाम् अशेषयन्नाम भवान् शेषवित् विशोषणं मनमथ दुर्मदामयन् समाधिभैषज्यगुणैर्व्यलीने यत् परिश्रमाम्भुर्वैवीचिमालिनी त्वया सतृष्णा सरिदार्य शोषिता असङ्गघर्मार्कगवस्थि तेजसा परन्ततो निर्वृतिधाम तावकं सुहृत्त्वयि श्रीशुभगत्वमश्नुते दुसंस्त्वयि प्रत्ययवत् प्रलीयते पवानुदासीनतमस्तयोरपि प्रभो परञ्चित्रमिदन्तवेहितं त्वमीदृशस्तादृश इत्ययं मम प्रलापलेशोल्पमतिर्महामुने अशेषमाहात्म्यमनीरयन्नपि शिवाय संस्पर्शेवामृताम्बुदे श्री स्वयंभुवरकृतमुक्तिप्राप्ताय श्रीनाथ जिनेन्द्राय नमो नमः। धर्मतीर्थमनघं प्रवर्तयन् धर्म इत्यनुमतः सतां भवान् कर्मकक्षमदहत्तपोग्निभिः शर्म शाश्वतमवाप शङ्करः देवमानवनिकाय सत्तमैरेजिसे परिवृतो व्रतो बुधैतारका परिवृतोति पुष्कलो यो मुनीव शशिलाञ्छनो मलः प्रातिहार विव वै परिष्कृतो देहितोऽपि विरतो भवान् भूतमोक्षमार्गमशिषन्नरामरान् नापि शासनफलैषिणातुरः कायवाक्यमनसां प्रवृत्तयो नाभवंस्तव मुनिश्च कीर्षया नासमीक्ष भवतः प्रवर्तयो धीरतावकमचिन्त्यमीहितं मानुषीं प्रकृतिमभ्यतीतवान् देवतासुपि च देवता यतः तेन नाथ परमासि देवता श्रेयसे जिन वृष प्रसीदनः इति श्री सुदत्तकृतमुक्तिप्राप्ताय श्री धर्मनाथ जिनेन्द्राय नमो नमः। विधाय रक्षां परतः प्रजानां राजा चिरञ्यो प्रतिमप्रतापः व्यदात् पुरस्तात् सुतेव शान्तिर्मुनिर्दया मूर्तिर्वाग शान्तिं चक्रेण यः शत्रुभयङ्करेण जित्वा नपः सर्वनरेन्द्रचक्रं समाधिचक्रेण पुनर्जगाय महोदयो दुर्जयमोहचक्रं राजश्रिया राजसुराजसिंहो राजयो राजसुभोगतन्त्रः आर्हन्ते लक्ष्म्या पुनरात्मतन्त्रो देवासुरोदार सभेरराज यस्मिन्नभूद्राजनिराजचक्रं मनोदयादीदिति धर्मचक्रं पूज्ये मुहुः प्राञ्जलिदेवचक्रं ध्वानोन्मुखे ध्वंसिकृतान्तचक्रं स्वदोष शान्त्या विहितात्मशान्तिः शान्तिर्विधाता शरणङ्गतानां भूयाद्भवक्लेशभयोपशान्तैः शान्तिर्जिनो मे भगवान् शरण्यः इति श्री कुन्तुर्कूटमुक्तिप्राप्ताय श्री शान्तिनाथ जिनेन्द्राय नमो नमः। कुन्तुप्रवृत्तिखिलसत्त्वदयेकतानः कुन्थुर्जिनोज्ज्वरजरामरणोपशान्तैः त्वन्धर्मचक्रमिः वर्तयसे स्म भूत्यै भूत्वा पुराक्षितिपतिस्वरचक्रपाणिः तृष्णार्चिषः परिदहन्ति न शान्तिरासामिष्टेन्द्रियार्थवयो वै परिवृद्धिरेव स्थित्येव काय परितापहरन् निमित्तमित्यात्मवान् विषयसौख्ये पराङ्मुखो भूत् बाह्यन्तपः परं दुश्चर्माचरन्स्त्वमाध्यात्मिकस्य तपसा परिभ्रङ्गणार्थं ध्यानन्निरस्य कलुषद्वयमुत्तरस्मिन् ध्यानद्वये भवति शेतिशयोपपन्ने हुत्वा स्वकर्मकटुकप्रकृतिश्चतस्रो रत्नत्रयातिशय तेजसि जातवीर्यः बभ्राजसे सकलवेदविधिर्विनेता व्यभ्रे यथा वियतिदीप्तरुचिर्विवस्वान् यस्मान् मुनीन्द्र तव लोकपिता महाद्या विद्या विभूतिकणिकामपि नाप्नुवन्ति तस्मात् भवन्तमजमप्रतिमेयम्
समार्याः स्तुत्यं स्तुवन्ति सुधियः स्वहितैकतानाः। इति श्री ज्ञानदर्कुटमुक्तिप्राप्ताय श्री कुन्तुना जिनेन्द्राय नमो नमः। गुणस्तोकं सदुल्लङ्घ्य तद्बहुत्व कथास्तुतिः आनन्त्याते गुणा वक्तुमशक्यास्तैः सा कथं तथापि ते मुनीन्द्रस्य यतो नामापि कीर्तितं पुनाति पुण्यकीर्तेनस्ततो ब्रूयाम किञ्चन। लक्ष्मी विभव सर्वस्वं मोक्षोश्चक्रलाञ्छनं साम्राज्यं सार्वभौमन्ते जरत्तरणमिभाभवत् तव रूपस्य सौन्दर्यं दृष्ट्वा तृप्तिमनापिवान् द्वयक्षशक्रः सहस्राक्षो बभूवौ विस्मय मोहरूपो रिपुः पापः कषायभटसाधन दृष्टिसम्पदुपेक्षास्त्रैस्त्वया धीरपराजितः कन्दर्पस्योद्धरोद्धर्पस्त्रैलोक्यविजयार्जितः हे पयामास तं धीरे त्वयि प्रतिहतोदया आयत्यांच तदा त्वेचा दुःखयो निर्दुरुत्तरा तृष्णा नदी त्योत्तीर्णा विद्यानावा विविक्तया अन्तकः कन्दको निर्णाम जन्मज्जरसखा सदा त्वामन्तकान्तकं प्राप्य व्यावृत्तः कामकारता भूषावेशा यदत्यागी विद्यादमदया परं रूपमेव तवाचष्टे धीरदोषविनिग्रहं समन्ततोऽङ्गभाषां ते परिवेशेण भूयसा तमोवायमपाकीर्ण मध्यात्मं ध्यान तेजसा सर्वज्ञज्योतिषोद्भूतस्तावको महिमोदय कन्न कुर्यात् प्रणम्रं ते सत्त्वन्नाथ सचेतनं तौ वाग्मृतं श्रीमत्सर्वभासा स्वभावकं प्रीणीयत्यमृतं यद्वत् प्राणिनो व्यापि संसदि अनेकान्तात्मदृष्टिस्ते सती शून्यो विपर्यय ततः सर्वं रषोक्तं स्यात् तद्योक्तं स्वघातत ये परिस्खलितो निद्राः स्वदोषेव निमीलिनः तपस्विनस्ते किं कुर्युरपात्रं तन्मतः श्रियः ते तन्सुखातिनं दोषं समीकर्तु मनीश्वराः त्वद्यसः स्वहनो बालास्तत्त्वा वक्तामृतां श्रिताः सदेकनित्यवक्तव्यास्तद्विपक्षाश्रियेनयाः सर्वथेते प्रदुष्यन्ति पुष्यन्ति स्यादिति हते सर्वथा नियमत्यागी यथा दृष्टमपेक्षकः स्यात् शब्दस्तावके न्याये नान्ये सामात्मविद्विषाम् अनेकान्तोऽप्यनेकान्तः प्रमाणनय साधनः अनेकान्तः प्रमाणात् ते तदेकान्तोऽर्पितान्यात् इति निरुपमि युक्तशासनः प्रीहिति योगगुणानुशासनः अर्जुनदं तीर्थनायकस्त्वमें सतां प्रतिबोधनायकः मतिगुणव्यवहानुरूपतस्त्वयि वरदागं दृष्टिरूपतः गुणकृसिमपि किञ्चिनोदितं मम भवता दुरितासनोदितम् इति श्रीनाटकूटमुक्तिप्राप्ताय श्री अर्णाजिनेन्द्राय नमो नमः। यस्य महर्षे सकलपदार्थ प्रत्यवबोधः संजनि साक्षात् सामरमर्त्यं जगदपि सर्वं प्राञ्जलिभूत्वा प्रणिपतते स्म यस्य च मूर्तिः कनकमयीव स्वस्वरदाभाकत परिवेशा वागपि तत्त्वं कथयतु कामा स्यात्पदपूर्वारं यति साधून् यस्य पुरस्ताद्विगलितमाना न प्रतितीर्था भुवि वदन्ते भूरपि रम्या प्रतिपदमासीत् जातविकोशाम्बुज मृदुहासा यस्य समन्ताज्जिन शिशिरांसो शिष्यकसाधुग्रहविवोभूत् तीर्थमपि स्वञ्जनन समुद्र त्रासित सत्तोत्तरण पथोग्रं यस्य च शुक्लं परम तपोग्निर्ध्यानमनन्तं दुरितमदाक्षीत् तञ्जन सिंहं कृतकर्णीयं मल्लिमसल्यं शरणमितोऽस्मि इति श्री सम्बलकृतमुक्तिप्राप्ताय श्री मल्लिनाजिनेन्द्राय नमो नमः। अधिगत मुनिसुब्रतस्थितिर्मुनिवृषभो मुनिसुब्रतो नघ मुनिपरिषदि निर्भवो भवानुडुपरिषद परवीत सोमवत् परिणतशिखिकण्ठरागया कृतमदनिग्रह विग्रहावया तबुजिन तपसः प्रसूतया ग्रह परिवेश रुचेव शोभितं शशिरुच शुक्ललोहितं सुरभितरं विरजो निजं वपुः तव शिवमति विस्मयन्यते यद्यपि च वाङ्मनसि यमीहितं स्थितिजनन निरोधलक्षणं चर्मचरं च जगत् प्रतिक्षणम् इति जन सकलज्जलाञ्छनं वचनमिदं वदतां वरस्यते द्वैतमलकलङ्कमस्तकं निरुपमयोगबलेन निर्दहन् अभवद्भव सौख्यवान् भवान् भवतु ममापि भवो पुषान्तये इति श्री निर्जरकुटमुक्तिप्राप्ताय मुनिश्रुतनाथाय नमो नमः। स्तुतिः स्तोतुः साधो कुशलपरिणामाय सतदा भवेन्मा वा स्तुत्य फलमपि ततस्तस्य च सतः किमेवं स्वाधीन्यात् जगति सुलभे श्रायस्पथे स्त्वान्नत्वा विद्वान् सततमविपूज्यन्नमिजिनं त्वया धीमन् ब्रह्म प्रणदि मनसा जन्म निगिलन् समूलं निर्भिन्नं त्वमसि विदुषां मोक्षपदवी त्वयि ज्ञानज्योतिर्विभव किरणैर्भाति भगवन् न भुवन खद्योता इव शुचिर्वावन्यमतया विधेयं वार्यञ्चानुभयमुभयं मिश्रमपि तद् विशेषै प्रत्येकन्नियम विषयैश्च परिमितैः सदान्योन्यापेक्षैः सकलभुवनज्येष्ठगुरुणा त्वया गीतं तत्त्वं बहुनैव विवक्षेतर्वशात् अहिंसा भूतानां जगति विदितं ब्रह्म परमं न सा तत्रारम्भोऽस्तेणुरपि च यत्राश्रमविधौ ततस्तत्सिद्ध्यर्थं परमकर्णो ग्रन्थमुभयं भवाने वात्याक्षीन् न च विकृतवेषोपदिरतः वपुर्भूषावेशौ व्यवधिरहितं शान्तकरणं यतस्ते सञ्चष्टे स्मरशर्विषातङ्कविजयं विना भीमै शस्त्रै हृदयहृदयामर्षविलयन् ततस्त्वन्निर्मोहः शरणमशिनः शान्तिनिलयः इति श्री मित्रकूटमुक्तिप्राप्ताय श्री नवीनाजिनेन्द्राय नमो नमः। भगवान् ऋषि परमयोगदहन हुतकलमशेन्दनः ज्ञान विपुलकिरणैः सकलं प्रतिबुद्ध्य बुद्धकमलायते क्षणः हरिवंशकेतुरनवद्य विनयदं तीर्थनायकः शीलजलधिरवोऽस्त्वमरिष्टने मिजिनकुञ्जरोजरः हृदसेन्द्रमौलिमणिरत्नकिरण विसरोपचुम्बितं पादयुगलममलं भवतो विकसत्कुशैशैदलारुणोदरं नखचन्द्ररश्मिकवचातिरुचिरशिखराङ्गुलिस्थलं स्वार्थनियतमनसः सुधियः प्रणमन्ति मन्त्रमुखरामहर्षयः द्युतिमद्रथाङ्गरविबिम्बकिरणजटिलांशुमण्डलः नीलजलदजलराशि बपुः स बन्धुभिर्गरुडकेतुरीश्वरः हलभ्रच्यते स्वजनभक्तिमुदितहृदयौ जनेश्वरौ धर्मविनयरसिकौ सुतराञ्चरणारविन्दयुगलं प्रणेमतुः ककुदं भुवः खचरयोषि दुसित्शिखरैरलङ्कृतः मेघपटलपरिभीतटस्थौ लक्षणानि लिखितानि वज्रिणा वहतीति तीर्थमृषिभिश्च सततमभिगम्यतेद्य च प्रीतिवितहृदयै परितो भ्रशमूर्जयन्तीति विश्रुतोचलः बहिरन्तरप्युभयता च करणमभिघातिनार्थकृत् नाथयुगपदखिलञ्च सदा त्वमिदन्तलामलकवद्विवेदित अतएव ते बुधनुतस्य चरितगुणमद्भुतोदयं न्यायविहितमवधार्जने त्वयि सुप्रसन्न मनसा स्थिता वयम् इसी ऊर्जङ्कृतमुक्तिप्राप्ताय श्री अश्विनीजिनेन्द्राय नमो नमः। तमालनीलैः सदुनस्तणितगुणैः प्रकीर्ण भीमा शनिवायुव्रष्टभिः बलाहकैर्वैरिवशैरुपद्रतो महामनायो न च चालयोगत बृहत्फणामण्डलमण्डपेन यन् स्वरत्तडितपिङ्गरचोपसर्गिणं जुगुहनागोधरणो धराधरं विरागसन्ध्यातडिदम्बदो यथा सुयोगनिस्त्रिंश निशातधार्या निशातयो दुर्जय मोहविद्विषम् अवापदार्हन्त्यमचिन्त्यमद्भुतं त्रिलोकपूजातिशयास्पदं पदम् अमीश्वरं वीक्ष्य विधूतकल्मषं तपोधनास्तेऽपि तथा बुभूषवः बनौकशः स्वश्रमबन्ध्यबुद्धया क्षमोपदेशं शरणं प्रपेदिरे ससत्कृत
सत्य विद्या तपसां प्रणायकः समग्र धीरुग्रकुलाम्बुरांशुमान् मया सदा पार्श्वजिनः प्रणम्यते विलीन मिथ्या पद दृष्टि विभ्रमः। इसी श्रृणवत्कृतं मुक्ति प्राप्ता चिंतामणि पाषाणा जनेन्द्राय नमो नमः। कीर्त्या भुवि भासितया वीरत्वं गुण समुच्चया भासितया भासोडु सभासितया सौम्यं व्योम निकुंद शोभासितया तव जन शासन विभो जयति कलावपि गुणानुशासन विभो दोषक शासन विभो स्तुवन्ति चैनं प्रभाकर शासन विभो अनुवध्य स्याद्वादस्तव द्रष्टेष्टा विरोधितः स्याद्वादः इतरो न स्याद्वादो दुतय विरोधान् मुनीश्वरा स्याद्वादः तमसि सुरासुरमहितो ग्रन्थिक सत्त्वाशय प्रणामामहिता लोकत्रय परमहितो नावरण ज्योतिरुज्ज्वलधामहिता सभ्यानाम् अभिरुचितं ददासि गुणभूषणं श्रियाचारुचितं मग्नं स्वस्यां रुचितं जयसि जमग्लाञ्छनं स्वकान्त्यारुचितं कञ्जनगत मदमायस् तव भावानां मुमुक्षुका मदमायः श्रेयान् श्रीमदमायस्त्वया समादेशि सप्रिया मदमायः गिरिभित्त्यवदानवतः श्रीमदेव दन्तिनः स्रवद्दानवतः तव संवादानुवतो गतमूर्जितमवगत प्रमादानवतः बहुगुण संपद सकलं परमतमपि मधुरवचन विन्यासकलं नय भक्त्यवतन् सकलं तव देव मतन् समन्त भद्रं सकलम् इति श्री पावापुरस्य पद्मश्रवणता मुक्ति प्राप्ता श्री वीरनाथ जनेन्द्राय नमो नमः। चतुर्विंशतितंक्रेभ्यो नमो नमः। समस्त सिद्ध क्षेत्रेभ्यो नमो नमः।